शन्नो देवी रविष्टयापो भवन्तु पीतये शम्यो रविष्टावन्तु नः धन्वनागा धन्वना चिन्तयम धन्वना तीव्रा समुदो जयेमात् धन्वना सर्वा प्रतिशोधयेमाः ॐ अस्यां देवताभ्यो नमो नमः आपो वायुगं सर्वं विश्वाभूतानि सर्वदेवताम् आपो भूर्भुवस्वर आपवोऽहं देवसत्त्वा सविता प्रसवेमश्विनोर्बाहुभ्याम् उष्णोस्ताभ्यामादतेत् या फलनीया फला पुष्पायाश्च पुष्पिणीं पूर्वस्पति प्रसोदा स्वानो मञ्चन्द्रकुम्भसहात् ॐ तस्मिन् ओम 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 परमधामावसुताहं मदग्नगरकामायाम् उद्योदावतारां ये मन्त्र्याः मन्त्रिसिद्ध्यर्थं मन्त्रिश्रीरों नमो नमः ओम रं सहस्राणपडु भगवान् सुदर्शनागच्छ स्वाहात् समरश्रीमती सुदर्शनायिनः श्रीशारविदंसमर्पयामीतम् ओम आपः शिवापस्सन्तु प्रतिवचनं शिवापस्सन्तु ओम गन्धाः ओम अक्षताः ओम पुष्पाणि ओम दक्षिणानि ओम दर्वाः अस्यां स्वामि नमः समाधीयतां समस्तं प्रजन्तु प्रसन्नास्मं दिववन्तः